नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। नेपाल राष्ट्रे समापन्ने निर्वाचने राष्ट्रीय स्वतंत्र संघः अथवा आरएसपी सुव्यक्ते भूरिपक्षे आरोहति स्म। फलप्रख्यापनं कृते 61 पार्लिमेंट मण्डलेषु 24,100 स्थानेषु आरएसपी संघस्य भूरिपक्षम् अलभत। द्वितीयस्थानम् आवहतः नेपाली कांग्रेस संघस्य 17 स्थानानि। भूतपूर्व प्रधानमन्त्रिणः ओली महोदयस्य कम्युनिस्ट संघः 7 स्थानानि च अलभन्त। आरएसपी युवनेता रैपर बालेन इति विख्यात गायकः बालेन्द्र शाह एव आरएसपी संघस्य विजयस्य सूत्रधारः। 10 वर्षाणि यावत् नेपाली हिप हॉप गायकः सः कुप्रसिद्ध नेपाल जन्सी कलापकाले काठ्मण्डू नगरपिता आसीत्। नगरपिता नेतृत्वस्थाने आरोहितः सः अनीतिं भ्रष्टाचारं विरुद्ध्य कृताः परिष्काराः जनानां समर्थनं सम्पादयितुं पर्याप्तम् आसीदिति ज्ञायते। कुक्कुटमांसम् ऊनमूल्ये लब्धुम् आरब्धस्य कुटुम्बश्री संघस्य केरला चिकन इति पद्धतिः कण्णूर् मण्डले वैपुल्यं प्राप्नोति। कुटुम्बश्री अङ्गानां कुक्कुटकर्षकाणां च एकदिनवयसां कुक्कुटशिशूनां तेषां सम्बन्धिनि अन्नम् औषधं च प्रदातुं निश्चिताय कुटुम्बश्री ब्रोइलर कर्षक निर्माण संघस्य नेतृत्वे एव एषा पद्धतिः। पक्वानि कुक्कुटानि केरला कुक्कुट संघद्वारा विक्रियन्ते। 1,000 प्रभृति 10,000 कुक्कुटानां परिपालने सौकर्यप्रदाः फार्म पद्धत्यः भागभाक्त्वेन नियोजयेत्। कण्णूर् मण्डले च अधुना 35 कुक्कुट फार्म प्रवर्तन्ते। नूतन कुक्कुटक्षेत्रस्य आरम्भ नवीकरणार्थं 1,50,00,000 रूप्यकाणि ऋणरूपेण प्रदातुं निश्चिताय च। धन्यवादः।